ಹರಿ ಓಂ ಶ್ರೀಮನ್ನಾರಾಯಣೀಯ ಮುಬ್ಬದಿ ಮೋಡವ ದಶಕ ಮಧುರಗರಾತ್ರ ನಿಯತವಾಧ ಯರ್ತಮಯತವಾಧ ಮಾರ್ತ ಪಶುಪಾಲ ಬಾಲಿ ಪಸುಪಾಲ ಮಾತ ಕಿಮಿದಂ ಕಿಮಿದಂ ಕಥಂ किमिदं किमिदं कदं वितीमाः समवेताः परिदेवितान्य कुर्वन् समवेताः परिदेवितान्य कुर्वन् निसमयतवाथयानवार्तां भृशमार्ताः पशुपालबालिकास्ताः किमिदं किमिदं कथं वितीमाः समवेताः परिदेवितान्य कुर्वन् करुणानिधिरेश नन्दसूनुः करुणानिधिरेश नन्दसूनुः कथमस्मान् विसृजे धनन्यनाथाः कदमस्मान् विसृजे दनद धनन्यनादाः बतनः किमु दैवमेवमासीदिति बत नः किमु दैवमेव मासीदिति तास्त्वद्गतमानसा विलेपुः तास्त्वद्गतमानसा विलेपुः करुणानिधिरेश कथमस्मान् विसृजे धनन्यनादाः वतनः किमु दैवमेवमासीदिति गतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च सह पित्रा निजमित्रमण्डलैश्च परितापभरं निदम्बिनीनाम् परितापबरं नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकं समयिष्यन् सखायमेकं चरमप्रहरे प्रतिष्ठमानः सः पित्रा निजमित्रमण्डलैश्च परितापभरं नितम् विनीनाम् शमयिष्यन् सखायमेकम् अचिरादुपयामि सन्निधिं वो अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः भविता साधुमयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये अमृताम्बुनिधौ निज निमज्जयिष्ये द्रुतमित्याश्वसिता मधुरकार्षीः ध्रुतमित्याश्वसिता वधूरकाशीः अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये ध्रुतमित्याश्वसिता मधूरकार्शीः सविषादभरं सयां च उच्चैः सविषादभरं स मा सयां च अतिदूरं वनिताभिरीक्ष्यमाणः अतिदूरं वनिताभिरीक्षमाणः मृदु तद्दिशि पातयन्नपाङ्गान् मृदु तद्दिशि पातयन्न पाङ्गान् सबलो क्रूरथेन निर्गतो भूः सबलो क्रूरथेन निर्गतो भूः सविषादभरं सयां च मुच्चैरतिदूरं वनिताभिरीक्ष्यमाणः मृदु तद्दिशि पातयन्नपाङ्गान् सबलो क्रूरथेन निर्गतो भूः अनसा बहुलेन वल्लभानाम् मनसा बहुलेन वल्लभानाम् मनसा चानुगतो वल्लभानां मनसा चानुगतो वल्लभानां वनमार्तमृगं विषण्णवृक्षम् वनमार्तमृगं विषण्णवृक्षम् समतीतो यमुना तटीमयासिः समतीतोयमुना तटीमया अनसा बहुलेन वल्लभानां मनसा चानुगतोऽथ वल्लभानां वनमार्तमृगं विषण्णवृक्षं समतीतोयमुना तटीमयासिः नियमाय निमध्यवारिणि नियमाय निमज्जवारिणि त्वामभिवीक्षाथ भी रथेऽपि गान्धिनेयः वामभिवीक्षदहृदेपि गान्धिनेयः विवसो जनि किन्विधं विभोस्ते विवसो जनि किन्विधं विभोस्ते ननु चित्रं त्ववलोकनं समं तात् ननु चित्रं त्ववलोकनं समं तात् नियमाय निमज्य वारिणि त्वामभिवीक्ष्याथ रथेऽपि गान्धिनेयः विवसो जनि किन्विदं विभोस्ते ननु चित्रं त्ववलोकनं समं तात् पुनरेश निमज्य पुण्यसालि पुनरेश पुरुषं त्वां परमं भुजङ्गभोगे पुरुषं त्वां परमं भुजङ्गभोगे भोगे अरिकम्बु गदाम्बुजैः स्फुरन्तम् अरिकम् अरिकम्बु गदाम्बुजैः स्फुरन्तम् सुरसिद्धौघ परीतमालुलोके सुरसिद्धौघ परीतमालुलोके पुनरेश निमध्य पुण्यसाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरं तं सुरसिद्धौघपरीतमालुलोके स तदा परमात्मसौख्यसिन्धौ तदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोरनुवृत्या अविलोक्य पुनश्च हर्षसिन्धोरनुवृत्या पुलकावृतो ययौ त्वां पुलकावृतोयौ त्वां सतदा तदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः विलोक्य पुनश्च हर्षसिन्धोरनुवृत्य पुलकावृतो ययौ त्वां किमु शीतलिमा महाञ्जले सीतलिमा महाञ्जले यत्पुलको साविति चोदितेन तेन यत् साविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धम् अतिहर्षनिरुत्तरेण सार्धं रथवासी पवने स पाहि मां त्वं रतमा रथवासी पवने स पाहि मां त्वं किमु शीतलिमा महाञ्जले यत्पुलकोसाविति चोदितेन तेन ஷ நருத்தரே சீ பவனே சாஹி மாம் இக்கட சாந்தாக்காரம் அனைக்கம் செப்பதா शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं सुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृत्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मधुरानगरयात्रानुबदि मूडव दशकं समाप्तम् ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಓಂ